नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। षष्ठीतत्पुरुषसमासस्य निषेधकसूत्राणाम् अध्ययनम् अथवा पुनस्मरणं जायमानमस्ति। तत्र गतवर्गे अस्माभिः अधिकरणवाचिना च इति सूत्रम् अधीतम् आसीत्। तत्र अधिकरणार्थे यः तप्रत्ययः विहितः अस्ति तस्य षष्ट्यन्तेन सह समासः न भवति इति निषेधकसूत्रमस्ति। अधिकरणवाचिना च इति सूत्रं तस्य विस्तृततया अस्माभिः अध्ययनं कृतमासीत्। इदानीं ततः अग्रे अग्रिमसूत्रमस्ति समासनिषेधार्थं कर्मणि च इति सूत्रं। तत् किञ्चित् पश्यामः। अत्र किं शुभदा भगिनी आरब्धुमिच्छति वा? आं भगिनि, एकनिमिषं। कर्मणि च, हा, कर्मणि च द्वितीये अध्याये द्वितीयपादे चतुर्दशं सूत्रम्। उभयप्राप्तौ कर्मणि द्वितीयपादे तृतीय अध्याये षट्षष्टितमं सूत्रम्। इति उभयप्राप्तौ कर्मणि इति सूत्रस्य द्वारा कर्मार्थे विहितं षष्ठ्यन्तं समर्थेन सुबन्तेन सह न समस्यते। कर्मार्थे विहितं षष्ठ्यन्तं समर्थेन सुबन्तेन सह न समस्यते। अर्थात् कर्मणि च या षष्ठी सा न समस्यते। अस्तु, कर्मणि च या षष्ठी सा न समस्यते। कर्मणि सप्तम्यन्तं च अव्ययं सुबामन्त्रिते पराङ्गवत् स्वरे इति इत्यस्मात् सूत्रात् सुप् इत्यस्य अनुवृत्तिः भवति। प्राक् कडारात् समासः इत्यस्मात् समासः इत्यस्य अधिकारः, सः सुपा इत्यस्य अधिकारः। षष्ठी इत्यस्मात् सूत्रात् षष्ठी इत्यस्य अनुवृत्तिः। न निर्धारणे इत्यस्मात् सूत्रात् न इत्यस्य अनुवृत्तिः। तत्पुरुषः इत्यस्य अधिकारः। अनुवृत्तिसहितसूत्रं कर्मणि षष्ठी सुप् सुपासः न तत्पुरुषः समासः च। कर्मणि षष्ठी सुप् सुपासः न तत्पुरुषसमासः च। अस्तु, कर्मणि च इति अन्यत् एकं षष्ठीसमासनिषेधकं सूत्रं। कर्मणि च इति सूत्रेण किं भवति इति चेत् उभयप्राप्तौ कर्मणि इति सूत्रेण यः षष्ठी उभयप्राप्तौ कर्मणि इत्यनेन यः कृद्योगा षष्ठी भवति तस्य अत्र निषेधः भवति। तर्हि कर्मार्थे विहितं षष्ठ्यन्तं समर्थेन सुबन्तेन सह न समस्यते। यदा उभयप्राप्तौ कर्मणि नाम कृत् प्रत्यये परे यदा उक्तं क्षम्यतां कर्म वा कर्ता वा उक्तः भवति तदा उभयप्राप्तौ उभयोः प्राप्तिः अस्ति। कर्मणः अपि षष्ठी भवेत्, कर्तुः अपि षष्ठी भवेत्। तदा पुनः वदतु तत् वाक्यं। कर्म कर्ता उक्तं भवेत् इति उक्तवती, पुनः वदतु तद् वाक्यम्। आम्, क्षम्यतां। तर्हि कृत् प्रत्यये परे यदा कर्ता वा कर्म वा अनुक्तः भवति। परे इत्युक्ते किं? तत्र परे इत्युक्ते किं? कृत् प्रत्ययः परे अस्ति चेत् नाम तत्र अग्रे उदाहरणमस्ति कृष्णस्य कृतिः। तत्र कृ इत्यस्य क्तिन् प्रत्ययः अस्ति विधीयते तदा परे इति न वदामः, अत्र कृद्योगे इति वदामः। हा, कृद्योगे, आम्, कृद्योगे। तर्हि कृत् प्रत्ययस्य योगे यदा कर्म वा कर्ता वा अनुक्तः भवतः तर्हि तेषां उभयोः षष्ठी प्राप्यते इति उभयप्राप्तौ कर्मणि उभयोः यदा षष्ठी प्राप्यते कर्तुः अपि च कर्मणः तदा कर्तुः षष्ठी विभक्तेः निषेधः उभयप्राप्तौ कर्मणि इत्यनेन उक्तमस्ति। तर्हि ज्ञापनं भवति यत् कर्मणः एव षष्ठी भवति इति। न भगिनी, क्षम्यतां पुनः एकवारं वदतु।
पुनः स्पष्टीकरणार्थम् एकवारं वदतु। आमाम्। तर्हि कृद्योगा षष्ठी इति अस्ति। कृत् प्रत्ययस्य योगे कर्ता वा कर्म वा अनुक्तः भवति, तदा कर्तुः अपि च कर्मणः षष्ठी प्राप्तः भवति। यदा उभयोः षष्ठी प्राप्तः भवति तदा एकक्षणम् उभयप्राप्तौ कृद्योगे कर्तृकर्मणो कृति इति सूत्रेण कर्तुः कर्मणः षष्ठीविभक्तिः भवति कृद्योगे, तत्तु समीचीनं। परन्तु उभयप्राप्तौ कर्मणि इति सूत्रेण कस्य षष्ठी भवति? उभयप्राप्तौ कर्मणि इत्यनेन कर्तुः षष्ठेः निषेधः भवति। केवलं कर्मणः एव षष्ठीविभक्तिः भवति। ज्ञापनं भवति यत् केवलं कर्मणः एव षष्ठी भवेत् इति। यतोहि अनेन सूत्रेण कर्तुः षष्ठीविभक्तेः निषेधः भवति। तर्हि कर्मणः एव षष्ठी शिष्यते, कर्म एव षष्ठीविभक्त्यां भवति, तदा सः षष्ट्यन्तं कर्म समर्थेन सुबन्तेन सह न समस्यते। नाम तत्र षष्ठी समासः षष्ठी तत्पुरुषः समासः न भवति। अतः षष्ठी तत्पुरुषसमासस्य निषेधकसूत्रं कर्मणि च इति। उभयप्राप्तौ कर्मणि इत्यनेन या षष्ठी कर्मणः प्राप्ता तस्य समासः न भवति इति कर्मणि च सूत्रं वदति, तस्य आशयः। अग्रे सूत्रद्वयं पठामि वा? तस्य आम्, अग्रे पठतु। इत्युक्ते तत्र सूत्रस्य कर्मणि च इति सूत्रस्य अर्थः सर्वैः बुद्धः वा? इत्युक्ते अत्र कर्मणि च इत्यनेन उभयप्राप्तौ कर्मणि इति सूत्रस्य आधारेण यदा कर्मणः षष्ठीविभक्तिः जायते तादृशषष्ट्यन्तपदस्य समर्थेन सुबन्तेन सह समासः न भवति इति कर्मणि च इति सूत्रस्य निषेधः। इत्युक्ते यत्र उभयप्राप्तिः अस्ति तत्र एव अस्य सूत्रस्य कार्यम्। एकस्मिन् एव वाक्ये कृद् प्रत्ययः प्रत्यान्तशब्दः अपि अस्ति, तस्य योगे कर्ता कर्म द्वयमपि अस्ति, कर्ता अपि अनुक्तः कर्म अपि अनुक्तं, तदानीं कर्मणः एव षष्ठीविभक्तिः भवति उभयप्राप्तौ कर्मणि इति सूत्रेण। तर्हि तादृश कर्मणि या षष्ठी प्राप्ता तस्याः समर्थेन सुबन्तेन सह समासः न भवति इति अत्र सूत्रार्थः अस्ति। अत्र कर्मणि अत्र अनुवृत्तिसहितसूत्रे कर्मणि षष्ठी सुपासः न तत्पुरुषः समासः च इति अस्ति। तत्र पदानां सम्बन्धः कः इति एकवारं वदति वा? आमाम्। कर्मणि षष्ठी यदा उभयप्राप्तौ कर्मणि इत्यनेन यदा कर्तुः कर्मणः च षष्ठी प्राप्यते, परन्तु कर्तुः षष्ठी निषिध्यते, तदा केवलं कर्मणि एव षष्ठी शिष्यते। तर्हि कर्मणि षष्ठी इति सुप्सुपासः नाम यः कोऽपि यः कोऽपि सुबन्त अस्ति वाक्ये सुप्सुपासः तत्र तत्पुरुषसमासः न भवति इति अर्थः। कर्मणि षष्ठी नाम कर्मणि यदा षष्ठी भवति तस्य समर्थेन सुबन्तेन सह नाम सुप्सुपा सह न तत्पुरुषः समासः, नाम तत्र समासः न भवति, तावदेव। समीचीनं। कर्मणि अपि च षष्ठी अनयोः कः सम्बन्धः? कर्मणि षष्ठी विशेषणविशेष्य अस्ति। कर्मणि किं विशेषणं किं विशेष्यं? तदेव चिन्तितम् अस्ति। कर्मणि षष्ठी इति षष्ठी इति विशेष्यं, कर्मणि इति विशेषणम्। तत्र समानविभक्तिकत्वम् अस्ति वा? अस्ति। नास्ति, क्षम्यतां। कर्मणि इति सप्तम्यन्तं, षष्ठी इति समानाधिकरणं नास्ति। तर्हि कथं विशेषणविशेषभावः? कर्मणि षष्ठी
कर्मणि षष्ठी भवति चेत् नाम तत्र सप्तमी अस्ति। भवत्याः चिन्तनं समीचीनमस्ति। कर्मणि इति विशेषणं, षष्ठी इति विशेषमिति समीचीनमस्ति, परन्तु अत्र समानादिकरण्यं नास्ति, व्यधिकरणम् अस्ति। व्यधिकरणं चेदपि विशेषणं भवितुम् अर्हति। किमर्थम् इत्युक्ते किं तस्य शब्दं ज्ञातमस्ति, परन्तु अहं किञ्चित् भयम् अनुभवामि, सम्यक् अस्ति वा नास्ति वा। न भयस्य भीतिः मास्तु, सम्यक् एव। कर्मणि इति विशेषणमस्ति। किमर्थं तत्र विशेषणमस्ति कर्मणि इति? कर्मणि इति विशेषणमस्ति यतोहि षष्ठी तु भवति, परन्तु कस्य षष्ठी, षष्ठेः विषये किञ्चित् अधिकम्, इतोपि अधिकं सूचयति इति कृत्वा षष्ठी का षष्ठी इति चेत् कर्मणि या भवति तादृशा षष्ठी इति। कीदृशयः षष्ठयः भवन्ति? कीदृशयः षष्ठयः भवन्ति? कर्तुः षष्ठी भवति, कर्मणः षष्ठी भवति, अधिकरणस्य षष्ठी भवति, अपि च सम्बन्धषष्ठी तु अस्ति एव। अत्र कृद्योग नाम एतानि एते त्रयः कृद्योगे तु द्वयमेव। तिस्रः कथं? तिस्रः षष्ठयः। कृद्योगे तिस्रः षष्ठ्यः इति वा? हा, कर्तुः कर्मणः अधिकरणः अधिकरणस्य अधिकरणविषये कृद्योगे, यतोहि हितप्रत्ययः कृत् प्रत्ययः अस्ति इति कृत्वा कृद्योगे इति वदति खलु? आम्, अस्तु, समीचीनम्। इति कृत्वा तत्र षष्ठयः भिन्नभिन्नषष्ठयः भवन्ति इति कृत्वा कर्मणि षष्ठी इति वदति चेत् अत्र कर्मार्थे या षष्ठी इति तत्र विशेषणविशेषभावः अस्ति। यद्यपि यदिकरणमस्ति, समानादिकरण्यं नास्ति, इत्युक्ते समानविभक्तिकत्वं नास्ति। कर्मणि अपि च षष्ठी अनयोः समानविभक्तिकत्वं नास्ति, तथापि अत्र कर्मणि इति पदं षष्ठी विभक्तिं व्यावर्तयति इति कृत्वा, पृथक् करोति इति कृत्वा कर्मणि इति पदं विशेषणमस्ति। अस्तु भगिनि, अग्रे पठतु। कर्तृकर्मणोः कृति 245 प्रयोगे कर्तरि कर्मणि षष्ठी विभक्तिः भवति। कृष्णस्य कृतिः जगतः कर्ता कृष्णः। भवत्याः ध्वनिः सम्यक् न श्रूयते भगिनि। मम लैन् मध्ये क्लेशः वा, भवत्याः लैन् मध्ये क्लेशः वा? किं? शुभदा भगिन्याः लैन् भगिनी। ओ, शुभदा भगिनी, भवत्याः लैन् मध्ये क्लेशः, तत्र मध्ये मध्ये कट् कट् भवति। अस्तु, एकनिमिषम्। भगिनी, अत्र विभक्तिपरिमाणं न वक्तुं शक्नुमः वा? कर्मणि षष्ठी विभक्तिपरिमाणम् इति तत्र सूत्रे एव साक्षात् कर्मणि इति षष्ठ्यन्तपदम् उक्तं, सप्तम्यन्तपदम् उक्तं खलु। इत्युक्ते अनुवृत्तिरूपेण आयाति चेत् विभक्तिपरिणामम् इति किमपि वदामः, परन्तु सूत्रे साक्षात् कर्मणि इति सप्तम्यन्तपदमेव अस्ति खलु। यत्र सूत्रे एव साक्षात् विभक्तेः योजना अस्ति, तदानीं तां विभक्तिं स्वीकृत्य एव वयं प्रतिपादनं कुर्मः, तस्य परिवर्तनं न कुर्मः। अत्र कथं कुर्मः इति चेत् कर्मणि इति विशेषणरूपेण अस्ति, षष्ठीविभक्तेः विशेषणरूपेण अस्ति इति वक्तव्यं, तावदेव। कर्मणि विषये या षष्ठी, हा श्रूयते भगिनि। इत्युक्ते सरला भगिनी, कर्मणि विषये या षष्ठी सा सुपासः न समस्यते। कर्मणि विषये षष्ठी इति तत्र विशेषणमस्ति। इत्युक्ते अन्येषु विषयेषु अपि षष्ठीविभक्तिः भवति, परन्तु अत्र कर्मणि विषये षष्ठी। कर्तृकर्मणोः कृति कृत्प्रयोगे कर्तरि कर्मणि च षष्ठी विभक्तिः भवति। कृष्णस्य कृतिः जगतः कर्ता कृष्णः। अपि च उभयप्राप्तौ कर्मणि पूर्वसूत्रेण या षष्ठी प्राप्ता सा अनेन सूत्रेण नियम्यते। उभयप्राप्तौ इति बहुव्रीहिः, उभयोः प्राप्तिः यस्मिन् कृति सः अयम् उभयप्राप्तिः। उभयप्राप्तौ कर्मणि एव षष्ठी विभक्तिः भवति, न कर्तरि। सो तदेव कर्तृकर्मणो कृति इत्यनेन कर्तृकर्मणोः कृति
इत्यनेन कृद्योगे कृत् प्रत्ययस्य योगे कर्ता अपि च कर्म अनुक्तः भवति तदा उभयोः षष्ठी भवितुम् अर्हति। कर्तरि वा कर्मणि वा षष्ठी विभक्तेः प्राप्तिः अस्ति। अतः कृष्णस्य कृतिः जगतः कर्ता कृष्णः, अत्र कृतिः कर्ता इति इत्यस्मिन् कृत् प्रत्ययस्य प्रयोगः दृश्यते। तदा कृष्णः इति तस्य कर्ता अस्ति। अपि च न श्रूयते भगिनि, मध्ये मध्ये भग्नः न श्रूयते, पुनः वदतु। न श्रूयते वा? इदानीं श्रूयते, पुनः वदतु। अस्तु, पुनः आरभतः। कर्तृकर्मणो कृति इत्यस्मिन् कृत् प्रत्ययस्य योगे कर्तरि अपि षष्ठी विभक्तिः भवितुम् अर्हति, कर्मणि अपि षष्ठी विभक्तिः भवितुम् अर्हति। तर्हि कृष्णस्य कृतिः जगतः कर्ता कृष्णः, अत्र तु कृतिः कर्ता इत्यस्मिन् कृत् प्रत्ययस्य प्रयोगः दृश्यते। क्तिन् अपि च तृच् प्रत्ययः अस्ति, तत्र तस्य योगे कृष्णः इति कर्ता दृश्यते। कृष्णः इति अनुक्तः अस्ति, तस्य षष्ठी विभक्तिः भवति। अतः कृष्णस्य कृतिः जगतः कर्ता कृष्णः, अत्र अपि जगत् इति कर्तृपदम् अस्ति, तस्य अनुक्तः भवति इति कृत्वा तस्य षष्ठी विभक्तिः भवति। अतः जगतः कर्ता कृष्णः इति भवति। तर्हि उभयप्राप्तौ कर्मणि इत्यस्मिन् तु यदा पूर्वसूत्रेण नाम कर्तृकर्मणो कृति इति सूत्रेण यदा षष्ठी उभयोः षष्ठी प्राप्ता भवति, कर्तुः अपि कर्मणः अपि षष्ठी या प्राप्ता भवति, तदा कर्तुः षष्ठी न भवेत् इति अस्य सूत्रस्य आशयः। अतः पूर्वसूत्रेण नाम कर्तृकर्मणोः कृति या सूत्रेण या षष्ठी प्राप्ता भवति, तत्तु अनेन सूत्रेण नियम्यते। तस्य नियमः भवति यत् कर्मणः अपि च कर्तुः षष्ठी प्राप्ता भवति चेत् कर्तुः षष्ठी निषिध्यते। तस्य ज्ञापनं भवति यत् केवलं कर्मणः एव षष्ठी तत्र अपेक्षिता अस्ति। तदनन्तरम् उभयप्राप्तौ इति बहुव्रीहि उभयोः प्राप्तिः यस्मिन् कृति सः अयम् उभयप्राप्तिः। उभयोः नाम कर्तुः अपि कर्मणः अपि प्राप्तिः यस्मिन् कृति यदा कृत् प्रत्ययस्य योगे, अतः कृति नाम परसप्तमी, सः अयम् उभयप्राप्तिः। उभयप्राप्तौ कर्मणि एव षष्ठी विभक्तिः भवति, न तु कर्तरि षष्ठी निषिध्यते इति उभयोः सूत्रयोः अर्थः इति। समीचीनं, सम्यक् भगिनि, धन्यवादः। धन्यवादः। अस्तु, अग्रे किम् अरुण भगिनी पठति वा? आं भगिनि। कर्तृकर्म तदभवत् उदाहरणम् अग्रे। आश्चर्यो गवाम् दोहः अगोपेन इति वाक्यम्। आश्चर्यः गावः देवः अगोपेन इति वाक्यं। वाक्यार्थमस्ति गोपं विहाय अन्यत् पुरुषः धेनूनां दोहनं करोति इति आश्चर्यविषयः। आश्चर्य अगोपः गाः दोग्धि इति वाक्ये गाः इति कर्मपदम् अस्ति। दोग्धि इति तिङन्तपदस्य स्थाने यदि कृत् प्रत्ययान्तभावार्थे प्रयोगे क्रियते तर्हि कर्ता कर्म च अनुक्तं भवति। यत्र कर्ता कर्म च अनुक्तं भवति अत्र उभयप्राप्तिः अस्ति इति कृत्वा केवलम् अनुक्ते कर्मणि एव षष्ठी भवति। उभयप्राप्तौ कर्मणि इति सूत्रेण। एतत् सूत्रं तु कर्तृकर्मणोः कृति इत्यस्य बाधकसूत्रम् अस्ति। ओके भगिनि, अत्र आश्चर्यः गावं दोहः आगोपेन इति वाक्यम्। ओके, अत्र
पदानि अस्ति गोपः विहाय अन्यपुरुषः धेनूनां दोहनं न कर्तुं शक्यते कृतम् इति आश्चर्यं विषयः। अत्र आश्चर्यः भगिनी अत्र आश्चर्यः गवां दोहः अगोपेन इति वाक्यं स्वीकृत्य लटिवाक्यं किं भवति तस्य? गोपः गाः दोहति भगिनि आश्चर्यः अगोपः गावः दोग्धं दहति गाः दोग्धि दोग्धि आश्चर्यः अगोपः गाः दोग्धि इति इदानीं दोग्धि इत्यस्य स्थाने दोहः इति स्थाप्य किञ्चित् प्रतिपादयतु। गोपः अत्र आश्चर्यः अगोपः गाः दोग्धि इति वाक्ये कर्ता किं कर्म किम्? अगोपः इति कर्ता गाः इति कर्म। समीचीनम्। इदानीं दोहः इति पदं स्थापयतु तत्र। दोग्धि इत्यस्य स्थाने दोहः इति पदं स्थाप्य संस्थाप्य वदतु। गोपाः आं दोहति किम्? अगोपः गां दोहति न दोहः इति कृदन्तपदं स्थापयतु भगिनि। लट्लकारस्य स्थाने कृदन्तपदं स्थाप्य इदानीं कृत् प्रत्ययान्तशब्दः कीदृशप्रत्ययान्तशब्दः कस्मिन् अर्थे विहितः अस्ति इति किञ्चित् वदतु। दोहः इति कीदृशपदमस्ति? दोहः कृत्प्रत्यय योजते न गोहः भवति भगिनि। कृत्प्रत्ययः तु अस्ति परन्तु कीदृशशब्दः? अत्र घै प्रत्ययान्तशब्दः। घै प्रत्ययान्तशब्दः यथा रामः इति अस्ति रम् धातुतः घै प्रत्ययं योजयामः चेत् रामः इति भवति। यथा तत्र रोगः त्यागः इत्यादयः शब्दाः सन्ति खलु घै प्रत्ययान्तशब्दः। तथा अत्र दोहः इति शब्दः गै प्रत्ययान्तशब्दः। कस्मिन् अर्थे अस्ति गै प्रत्ययान्तशब्दः? अत्र कर्त्रार्थे अस्ति भगिनि। कर्त्रार्थे न, कर्त्रार्थे नास्ति, भावार्थे अस्ति। भावार्थे दोहः इति पदं भावार्थे अस्ति। तर्हि इदानीं कस्य का विभक्तिः भवति? कर्तुः का विभक्तिः, कर्मणः का विभक्तिः? तृतीयविभक्ति भवति, कर्म प्रथमविभक्ति। गोपेन न, कर्तुः का विभक्तिः? तृतीयविभक्ति भगिनि। किमर्थं तृतीयविभक्तिः? भावार्थे कर्म एव क्रियाकार्यं सूच्यते। भावार्थे प्रत्ययः अस्ति चेत् किं सूचितं भवति? किम् उक्तं? कर्म एव उक्तम् अस्ति भगिनि। न न न, भावार्थे अस्ति चेत् कथं कर्म उक्तं भवति? क्रियापदमेव क्रिया दुह् धातु कार्यमेव सूचयति भावार्थं। क्रियामेव सूचयति। तर्हि किम् उक्तं? किमपि न उक्तं खलु? न, किमपि न उक्तं। यदि प्रत्ययः कर्त्रार्थे अस्ति तर्हि कर्ता उक्तः भवति। यदि प्रत्ययः कर्मार्थे अस्ति तर्हि कर्म उक्तं भवति। यदि प्रत्ययः भावार्थे अस्ति तर्हि कर्ता अपि अनुक्तः कर्म अपि अनुक्तः। किमपि न उक्तं, प्रत्ययेन किमपि न उक्तं भावार्थे अस्ति चेत्। तर्हि इदानीम् अनुक्तकर्मणि का विभक्तिः भवेत्? सामान्यतया अनुक्तं कर्ता कर्म अनुक्तम् अस्ति, तयोः षष्टिविभक्ति भवति। केन सूत्रेण? कर्तृकर्मणोः कृते सूत्रेण, परन्तु उभयप्राप्तौ कर्मणि इति सूत्रेण कर्म एव षष्टिविभक्ति भवति। सम्यक्। तर्हि कर्म किम् अस्ति अत्र? दोहः इति कर्म। किम्?
किमस्ति कर्म तत्र लटिवाक्यं भवती उक्तवती खलु लटिवाक्ये किम् अस्ति कर्म गोपः गोपः गाः दोग्धि इति अस्ति खलु किम् अस्ति कर्म तत्र एव गाः तत्र गौः एव तत्र कर्म अस्ति खलु तत्र किं गावः कर्म अस्ति खलु गावः कर्म अस्ति तर्हि कर्मणः षष्ठीविभक्तिः भवति अतः कर्मणः षष्ठीविभक्तिः करोति चेत् किं भवति षष्ठीविभक्तिं करोति चेत् किं भवति गोशब्दस्य षष्ठीविभक्तिः का गवाम् इति भवति खलु गवाम् तर्हि गवां दोहः इदानीं कर्तुः का विभक्तिः प्रथमाविभक्तिः न उक्तः चेदेव प्रथमाविभक्तिः अनुक्तः खलु कर्तरि तृतीय अगोपेन गावन् दोहः इति अगोपेन इति तृतीयाविभक्तिः अस्ति इदानीं वाक्ये किं कस्य का विभक्तिः इति अस्माभिः ज्ञातं तर्हि आश्चर्यः गवां दोहः अगोपेन इति वाक्यं जातं तर्हि अगोपेन इति कर्ता तृतीयविभक्त्याम् अस्ति गवाम् इति कर्म षष्ठीविभक्त्याम् अस्ति दोहः इति अत्र कृत् प्रत्ययः अस्ति तर्हि इदानीम् उभयप्राप्तौ कर्मणि इत्यनेन कर्मणः एव षष्ठीविभक्तिः जाता तर्हि इदानीं गवाम् अपि च दोहः अनयोः समासः भवति वा न भवति भगिनि कर्मणि च इति सूत्रेण न समासः न भवति सम्यक् कर्मणि च इति सूत्रेण निषेधः कृतः अस्ति उभयप्राप्तौ कर्मणि इत्यनेन कर्मणि या षष्ठी प्राप्ता तस्य सुबन्तेन सह समासः न भवति इति कृत्वा गोदोहः इति समासः न भवति इति अत्र सूत्रार्थः अस्ति समीचीनं सम्यक् तर्हि इदानीम् अग्रे उषा भगिनी अग्रे पठति वा दुह् प्रपूरणे इति धातुतः धै इति प्रत्ययः क्रियते चेत् दोहः इति कृत्प्रत्ययान्तशब्दः निष्पन्नः भवति वाक्यं भवति आश्चर्यः अगोपेन गवां दोहः इति दोहः इति पदस्य कर्म अस्ति गाः इति पदं सामान्यतया अनुक्तकर्मणि द्वितीया विभक्तिः भवति इति जानीमः परन्तु कृत्प्रत्ययस्य योगे अनुक्ते कर्मणि द्वितीया न भवति अपि तु षष्ठी भवति उभयप्राप्तौ कर्मणि इति सूत्रेण गाः इति कर्मणः कृद्योगे उभयप्राप्तौ कर्मणि इति सूत्रेण षष्ठीविभक्तिः प्राप्यते येन गवाम् इति रूपं सिद्धं भवति अगोपः इति अनुक्तकर्तः कर्तृकरणयोः तृतीया इति सूत्रेण तृतीया एव जायते गवाम् इति षष्ट्यन्तस्य पदस्य दोहः इति कृतन्तशब्देन सह यः षष्ठी समासः प्राप्तः षष्ठी इति सूत्रेण तस्य निषेधः क्रियते कर्मणि च इति सूत्रेण अतः षष्ठी तत्पुरुषसमासः न भवति व्यस्तप्रयोगः एव करणीयः आश्चर्यः गवां दोहः अगोपेन इति इदानीमेव वयं चर्चितवन्तः लटिवाक्यम् अस्ति आश्चर्यः अगोपः गाः दोग्धि इति लटिवाक्यम् अस्ति अत्र दोग्धि इति क्रियापदस्य स्थाने दोहः इति कृतन्तशब्दः वयं स्थापयामः चेत् कृतन्तशब्दः अस्ति कृत् योगे अस्ति इत्यनेन अनुक्तकर्ता अपि च दोहः इति भावार्थे अस्ति इत्यनेन अनुक्तकर्ता अपि च अनुक्तकर्म या षष्ठी विभक्ति भवितुम् अर्हति तत् नियम्यते कर्म एव षष्ठी भवति इत्यनेन उभयप्राप्तौ कर्मणि इति सूत्रेण कर्म एव षष्ठी विभक्ति भवितुम् अर्हति भवति तथा गाः इति पूर्वं यत् कर्मपदम् अस्ति तदेव षष्ठी विभक्ति भवति गवाम् इति गवां दोहः इत्यस्य कृते अनुक्त कर्ता
तृतीया विभक्ति एव भवति तथा अगोपेन इति भवति अगोपः इति पूर्व अगोपः दोग्धि इत्यस्य कृते अगोपेन दोहः इति भवति अगोपेन दोहः गवाम् आश्चर्यः अगोपेन गवां दोहः इति भवति आश्चर्यः अगोपेन गवां दोहः गवाम् इति षष्ट्यन्तपदं दोहः इति कृतन्तपदम् अत्र इदानीं समासः भवति वा इति चेत् कर्मणि च इति सूत्रं तत् समासस्य निषेधं क्रियते षष्ठी तत्पुरुषसमासः न भवति गवां दोहः आश्चर्यः गवां दोहः अगोपेन इत्येव व्यस्तप्रयोगमेव वक्तुं शक्यते सम्यक् समासः न भवति समीचीनं समासः न भवति इति अस्माभिः चर्चितं समीचीनम् इदानीम् अग्रिम उदाहरणं स्वीकृत्य किञ्चित् प्रतिपादयतु रोचते मे ओदनस्य भोजनं देवदत्तेन रोचते मे ओदनस्य रोचते मे फमि ओदनस्य भोजनं देवदत्तेन लघुवाक्यं चिन्तयामि देवदत्तः मम कृते ओदनं ओदनस्य भोजनं देवदत्तेन ओदनस्य देवदत्तेन ओदनं स्वीक्रियते अस्तु बट् रोचते मे इत्यस्य कृते इट्स् नाट् रिलेटेड् फॉर मी I like shouldn't say it in English ओदनस्य भोजनं देवदत्तेन तदा एव अस्ति चेत् भोजनम् इति कृतन्तपदं सो भुङ्क्ते इति स्थापयामि चेत् ओदनं देवदत्तः ओदनं भुङ्क्ते देवदत्तः ओदनं भुङ्क्ते इति लटि भुङ्क्ते इत्यस्य कृते कृतन्तपदं स्थापयामि भोजनम् इति कृतन्तपदं क्रियामेव भोजनम् इति क्रियामेव सूचयति भावार्थे अस्ति इत्यनेन कीदृशप्रत्ययः भोजनं वाट् इस् दट् लैक् ज्ञानं ल्युट् अस्ति ल्युट् प्रत्ययः ओदनस्य भोजनं देवदत्तेन भोजनम् इति ल्युट् प्रत्ययः कृद्योगे वयं जानीमः कृद्योगे अस्ति चेत् कर्ता अनुक्तकर्म षष्ठी विभक्ति भवति कर्तृकर्मणोः कृति अत्र भावार्थे अस्ति इत्यनेन कर्ता अपि अनुक्त कर्म अपि अनुक्त अनन्तरम् अस्ति उभयप्राप्तौ कर्मणि द्वयोः अपि अनुक्तः चेत् कर्म एव षष्ठी भवति इति उभयप्राप्तौ कर्मणि इति सूत्रं वदति कर्म इति ओदनं देवदत्तः इति कर्ता अत्र भोजनम् इति कृतन्तपदं तत् योगे कर्म एव षष्ठी भवति इत्यनेन ओदनम् इत्यस्य कृते ओदनस्य इति वयं वक्तुं शक्नुमः ओदनस्य भोजनम् अनुक्तकर्ता अत्र तृतीया विभक्ति एव भवितुम् अर्हति देवदत्तेन ओदनस्य भोजनं देवदत्तेन इति भवति अत्र कर्मणि च इति सूत्रेण षष्ठी समासः निषिद्धः भवति ओजनस्य अपि च बोधनम् इत्यस्य कृते षष्ठी समासः न भवति व्यस्तप्रयोगमेव करणीयः इति ओदनस्य भोजनं देवदत्तेन इति रोचते मे मे इत्यस्य का विभक्तिः चतुर्थी रुच् धातु मे इत्यस्य अन्यरूपं किम् अस्ति अन्यत् रूपं मह्यं रोचते देवदत्तः ओदनं भुङ्क्ते चेत् मह्यं रोचते इति तत्र वाक्यद्वयम् अस्ति मह्यं रोचते देवदत्तः भुङ्क्ते चेत् मह्यं रोचते इत्युक्ते मम पुत्रः देवदत्तः इति चिन्तयतु तदानीं मह्यं रोचते
तत्र देवदत्तः ओदनं भुङ्क्ते इति मह्यं रोचते। अस्तु अस्तु समीचीनम्। अस्तु भगिनि, धन्यवादः, सम्यक् उक्तवती। आम्, तर्हि इदानीम् अग्रे विजयलक्ष्मी भगिनी अग्रिमं करोति वा? साधु खलु पयसः पानं देवदत्तेन। प्रयत्नं करिष्ये। किमपि अद्य पठनं न अभवत्, सर्वं स्वीकृत्य। वदतु। साधु खलु पयसः पानं देवदत्तेन। साधु खलु इति तु केवलं प्रश्नरूपेण अस्ति। पयसः इति षष्ट्यन्तं, पानम् इति कृदन्तः, देवदत्तेन इति कर्तृपदस्य तृतीया। अतः लटीरूपं भवति साधु खलु देवदत्तः पयः पयः पयसि पयांसि पयः देवदत्तः पयः पिबति इति वा? सम्यक्। साधु खलु इत्यस्य अत्र तस्य किमपि कार्यं नास्ति, तस्य किमपि कार्यं नास्ति। साधु खलु इति त्यजतु। इदानीम् अस्माकम् अवधानं कुत्र भवेत्? देवदत्तः पयः पिबति इत्यत्र तत् स्वीकृत्य वदतु। अत्र देवदत्तः इति कर्ता, पयः इति कर्मपदं, पिबति इति क्रियापदं। क्रियापदस्य अत्र कृद्योगे ल्युडन्तरूपं पानम् इति। अतः कृति कर्तृकर्मणोः कस्मिन् अर्थे अस्ति पानमिति कस्मिन् अर्थे? कस्मिन् अर्थे इति न अवगच्छामि। किं प्रत्ययस्य कः अर्थः? प्रत्ययस्य कः, लिट् प्रत्ययस्य कः अर्थः? लिट् प्रत्ययस्य पानं करोति इति न, इत्युक्ते सामान्यतया प्रत्ययस्य कश्चन अर्थः भवति खलु। इदानीं तप् प्रत्ययः कस्मिन् अर्थे भवति? कर्त्रार्थे कर्मार्थे एवं वा? अस्तु, अत्र पानम् इति भावार्थे वा? भावार्थे अस्ति। अतः कर्ता प्रत्ययेन उक्तः अस्ति वा? प्रत्ययः भावार्थे अस्ति चेत् प्रत्ययेन किम् उक्तम्? सर्वं न जानामि भगिनी, रिविजन् न अभवत्। इत्युक्ते प्रत्ययः भावार्थे अस्ति चेत् किमपि न उक्तं, प्रत्ययेन किमपि न उक्तं। प्रत्ययः कर्तापि अनुक्तः, कर्म अपि अनुक्तः, सर्वम् अनुक्तमेव। तर्हि इदानीं विभक्तिनिर्णयः क्रियते। विभक्तेः का विभक्तिः अत्र भवति इति निर्णयः अस्माभिः क्रियते। यतोहि अनुक्तः, यदि प्रत्ययेन उक्तः चेत् तत्र निर्णयस्य आवश्यकता नास्ति खलु, साक्षात् प्रथमाविभक्तिः भवति। यदि प्रत्ययः कर्तृर्थे अस्ति चेत् कर्तुः प्रथमाविभक्तिः। प्रत्ययः अनुक्तः चेत्, प्रत्ययेन अनुक्तः चेदेव विभक्तेः निर्णयः भवति खलु। तर्हि अत्र पानम् इति भावार्थे अस्ति। तर्हि इदानीं वदतु। भावार्थे अस्ति इति कृत्वा कर्ता अपि अनुक्तः, कर्म अपि अनुक्तम्। तर्हि अतः अत्र कर्मणि च इति सूत्रस्य बाधकः उभयप्राप्तौ कर्मणि इति अहं विस्मृतवती भगिनी। उभयप्राप्तौ कर्मणि इति कर्मणः भवति इति उभयप्राप्तिः यत्र अस्ति इति कृत्वा कर्मणः षष्ठीविभक्तिः। कर्म अत्र कर्म किमस्ति? कर्म किमस्ति? कर्म तु पयः इति। तस्य षष्ठीविभक्तिः पयसः। इदानीं कर्तुः का विभक्तिः? कर्तुः कर्तृकर्मणोस्तृतीया इत्यनेन कर्तृकरणयोस्तृतीया।
कर्तृकरणयोस्तृतीया इत्यनेन तृतीया विभक्ति भवति। अनुक्तकर्तरि तृतीया विभक्तिः अनुक्तकर्तरि आम् आम् इति कृत्वा अग्रिमसप्ताहे सर्वं पठित्वा आगच्छामि। अद्य अस्माकं लेऔट् मध्ये दाण्ड्या इति बहु कोलाहलम्, अतः पठितुमेव न शक्तवती, श्रोतुं न शक्तवती। अस्तु अस्तु, नास्ति चिन्ता। तर्हि देवदत्तेन पयसः पानम् इति वाक्यं सिद्धं। तर्हि इदानीं तत्र कर्मणि च इति अस्माकं प्रकृतसूत्रस्य विषयः कः? अत्र समासः न भवति, षष्टितत्पुरुषसमासः न भवति इति तयोः पूर्वस्य उषा भगिनी उक्तवती खलु, अत्र समासः न भवति तदेव। परन्तु कयोः पदयोः प्रायः पयसः पानम् इत्यनयोः वा? सम्यक् सम्यक्। पयसः इति षष्ट्यन्तपदस्य पानम् इति पदेन सह समासः न भवति इत्येव। न भवति। ऊहां कृतवती। सम्यक् सम्यक्, समीचीनतया कृतवती ऊहाम्। अस्तु, धन्यवादः भगिनी। इदानीम् अग्रे किम् उमा भगिनी अग्रिमं करोति वा? विचित्रासूत्रस्य कृतिः पाणिनिना। कर्तुमिच्छति वा? किम् उच्चैः वदतु, कर्तुमिच्छति वा न वा? पठामि भगिनि। वदतु। वाक्यार्थः अस्ति कोपं कुत्र अस्ति भवती? अन्यस्मिन् गृहे। अन्तिम उदाहरणमस्ति विचित्रासूर्यस्य सूत्रस्य कृतिः पाणिनिना। विचित्रासूत्रस्य कृतिः पाणिनिना। लटिवाक्यं किम् अस्ति? पाणिनिः सूत्रस्य कृतिः अस्तु, तर्हि किं शुभदा भगिनी सहायं करोतु। विचित्रासूत्रस्य कृतिः पाणिनिना। अत्र कृतिः इति कृदन्तं, कृ इति धातुतः क्तिन् प्रत्ययः, तस्य लटिरूपम् अत्र कृ इत्यस्य लिट् लकारे चकार इति भवेत्। पाणिनिः किमर्थं लिट् लकारः? अत्र लट् लकारं स्वीकृत्य वदतु। अस्तु, पाणिनिः सूत्रं करोति इति सरलं वाक्यं भवेत्। पाणिनिः सूत्रं करोति इति। विचित्रा इति तु अनन्तरं तस्य विचारः भवेत्। अस्माकम् अवधानं तु अत्र एव पाणिनिः सूत्रम् अकरोत्। अधुना कृ इति धातुतः कृत् प्रत्ययः, अतः कृतिः इति कृत् प्रत्ययेन कर्ता तु अनुक्तः अस्ति इति कृत्वा कर्तृकरणयोस्तृतीया इति सूत्रेण कर्तुः तृतीया एव जायते, अतः पाणिनिना इति भवति। कृतिः इति सूत्रस्य कृतिः इति भवति। सूत्रम् अपि कृतिः इत्यनेन अनुक्तमेव। कृत् प्रत्ययेन कर्म अपि अनुक्तः अस्ति, अतः अत्र तु उभयप्राप्तौ कर्मणि इत्यनेन तस्य षष्ठी, कर्तृकर्मणौ कृति इत्यनेन तस्य षष्ठी भवति। अपि च पाणिनिना इत्यस्य कर्तृकर्मणोः कृति इत्यनेन षष्ठी भवति इति किमर्थं वदति?
केवलम् उभयप्राप्तौ कर्मणि इत्यनेन कर्तुः षष्ठी निषिध्यते, तर्हि उभयोः मेलनेन एव कर्मणः षष्ठी इति मम अवगमनम्। न उभयप्राप्तौ इत्यत्र उभयप्राप्तौ इत्यनेन तत्र षष्ठीविभक्तिः कर्तुः षष्ठीविभक्तिः न भवति, परन्तु कर्मणः षष्ठीविभक्तिः भवति अनेन सूत्रेण। अस्तु, यथा रात्सस्य इति सूत्रं नियमसूत्रम् इति कृत्वा रेपात् परस्य सकारस्य एव लोपः इति कृत्वा रेपात् परस्य सकारस्य लोपः रात्सस्य इत्यनेनैव भवति खलु, न तु पूर्वसूत्रेण संयोगान्तस्य लोपः इत्यनेन न भवति खलु। केचन जनाः उभयोः अपि प्राप्तिः अस्ति इति वदन्ति। लिटिल् कन्फ्यूस्ड्। अत्र उभयोः प्राप्तिः इति न, तत् केचन जनाः के ते जनाः इति अहं न जानामि के ते जनाः इति, परन्तु रात्सस्य इत्यस्य यथा तत्र पितुः इत्यत्र रात्सस्य इत्यस्य कार्यमस्ति खलु, पितुः इत्यत्र रेपात् परस्य सकारस्य लोपः, ऋकारान्तशब्दानां विषये तत्र रात्सस्य इत्यस्य कार्यम् अस्ति। तर्हि तत्र रात्सस्य इति नियमसूत्रं यद्यपि अस्ति तथापि तेन एव सूत्रेण कार्यं जायते, न तु संयोगान्तस्य। यद्यपि संयोगान्तस्य लोपः इति कार्यं प्राप्तमस्ति, यत्र पदान्ते संयोगः अस्ति तदानीं संयोगान्तस्य लोपः इत्यनेन प्राप्तमस्ति, तथापि तत्र रात्सस्य इति किं वदति, रेपात् परस्य सकारस्य एव लोपः न अन्यस्य। तर्हि अस्मिन् सूत्रे निषेधः अपि अस्ति, रेपात् परस्य सकारं विहाय अन्यः वर्णः अस्ति चेत् तस्य लोपः न भवति इति निषेधः अपि, निषेधकार्यम् अपि अस्ति। अपि च सकारस्य लोपः इत्यपि अस्ति, कार्यद्वयम् अस्ति, अतः सकारस्य लोपः पूर्वेण सूत्रेण भवति इति वयं न वदामः। अस्तु, एवम् अत्रापि उभयप्राप्तौ कर्मणि इत्यनेन कर्तुः षष्ठी न भवति, परन्तु कर्मणः एव षष्ठी। कर्मणः एव षष्ठी। अस्तु, तर्हि उभयप्राप्तौ कर्मणि इत्यनेन कर्मणः षष्ठी भवति, यतोहि अत्र कर्म इति अनुक्तः कृति इत्यनेन कर्म अनुक्तः अस्ति इति कृत्वा उभयप्राप्तौ कर्मणि इत्यनेन कर्मणः षष्ठी भवति, अतः सूत्रस्य इति भवति। सूत्रस्य कृतिः पाणिनिना इति। अत्र एकः प्रश्नः भगिनी, तत्र अस्मिन् परिस्थितौ कृत् प्रत्ययः तु कर्मार्थे भवति, तदा एव एतत् सर्वं भवति खलु। कृत् प्रत्ययः कर्मार्थे न, कृत् प्रत्ययः भावार्थे भवति चेदेव, भावार्थे न तु कर्मार्थे। कर्मार्थे अस्ति चेत् कर्म उक्तं भवति खलु। अतः अत्र अपि च अन्यः अपि विषयः अस्ति, भवती किम् उक्तवती, किं सूत्रस्य इत्यस्य कर्तृकर्मणो कृति इत्यनेन षष्ठीविभक्तिः भवति इति उक्तवती खलु। तर्हि कर्तुः का गतिः, कर्तुः षष्ठीविभक्तिः न भवति, कर्मणः एव षष्ठीविभक्तिः भवति, कर्तृकर्मणो कृति इत्यनेन षष्ठीविभक्तिः भवति इति उक्तवती। परन्तु अस्मिन् सूत्रे स्पष्टतया उक्तमस्ति कौमुद्याम् अपि च अन्यत्रापि यत् उभयप्राप्तौ कर्मणि इति सूत्रेण या षष्ठीविभक्तिः प्राप्ता अस्ति कर्मणः विषये, कर्मणः षष्ठी या प्राप्ता अस्ति तस्य समासः न भवति इति स्पष्टतया उक्तमस्ति। यदि तत्र कर्मणः षष्ठीविभक्तिः कर्तृकर्मणो कृति इत्यनेन भवति इति वदति चेत् तदानीं समासनिषेधः न स्यात् खलु। अस्तु, अपि च भवत्याः अन्यः प्रश्नः कः? तदेव अत्र सूत्रस्य कृतिः पाणिनिना, कृतिः इति प्रत्ययः, कृत् प्रत्ययः, तेन प्रत्ययेन सूत्रम् अपि अनुक्तः, अपि च पाणिनि अपि अनुक्तः। तर्हि पाणिनिना इति तृतीया विभक्तेः तत् पाणिनि इत्यस्य अपि षष्ठी भवितुम् अर्हति, परन्तु तत्तु भवति, तद् न भवति यतोहि इति मम अवगमनं, मम विचारः मे बि राङ्ग्। पाणिनिना षष्ठीविभक्तिः पाणिनि तत्र किमस्ति, शेषे विभाषा इति अस्ति खलु, विकल्पेन भवति, इत्युक्ते वार्तिकेन विकल्पेन षष्ठीविभक्तिः कर्तुः अपि विकल्पेन भवति, तृतीया अपि भवितुमर्हति अथवा षष्ठी अपि भवितुमर्हति, तत्र अस्माकं विकल्पः अस्ति। परन्तु सूत्रकारेण तद् न उक्तं, सूत्रकारस्य अनुरोधेन सूत्राणि रचितानि। अत्र
उभयप्राप्तौ कर्मणि इत्यत्र सूत्रकारेण नोक्तं यत् कर्तुः षष्ठी अपि भवति तृतीया अपि भवति विकल्पेन इति नोक्तम् इति कृत्वा अत्र यानि उदाहरणानि सन्ति सर्वं सूत्राधारेण ये उदाहरणानि सन्ति परन्तु यथा भवती वदति पाणिनिना पाणिनेः इति उभयतापि भवितुम् अर्हति परन्तु उदाहरणेषु तथा नास्ति अत्र। तर्हि पाणिनेः सूत्रस्य कृतिः इति अपि भवितुम् अर्हति इति अपि भवितुमर्हति सम्यक् इति अपि भवितुमर्हति नास्ति क्लेशः। परन्तु यथा अत्र व्याख्यानेषु उदाहरणानि सन्ति तथैव मया स्वीकृतानि इति कृत्वा पाणिनिना इति तावदेव मया उक्तं परन्तु वयं सर्वे जानीमः शेषे विभाषा इति वार्तिकमस्ति इति कृत्वा विकल्पेन षष्ठीभक्तिः अपि भवति इति वयं जानीमः कर्तुः विकल्पेन षष्ठीभक्तिः अपि अस्ति इति वयं जानीमः। अस्तु अस्तु भगिनी एकः प्रश्नः श्रूयते वा? आमां वंशी भगिनी वदतु। विचित्रा केन सह विचित्रा कृतिः इति भवति वा? तर्हि वाक्यं किं भवति सम्पूर्णं पाणिनिना विचित्रा सूत्रस्य विचित्रा कृतिः इति भवति वा? यदि आमां पाणिनिना सूत्रस्य विचित्रा कृतिः इति एव भवति। तर्हि लटि किं भवति भगिनी? पाणिनिः विचित्रं सूत्रं कृतवान् इति वा? न विचित्रं सूत्रम् इति न, सूत्रं विचित्रं नास्ति, तस्य कार्यं विचित्रमस्ति। अत्र भवती एव इदानीम् उक्तवती खलु विचित्रा इति कृतिः इत्यस्य विशेषणं। कृतिः इत्यस्य विशेषणं तदेव लटि परन्तु तर्हि विचित्रम् इति भवेत् नपुंसकलिङ्गे क्रियाविशेषणं विचित्रं क्रियाविशेषणं भवेत् सत्यं क्रियाविशेषणं विचित्रं करोति तर्हि पाणिनिः सूत्रं विचित्रं करोति। किं स्पष्टं वा? आमां स्पष्टमस्ति धन्यवादः। विचित्रं सूत्रम् इति वदने सूत्रस्य विशेषणम् इति भाति खलु? आमाम् अत्र सूत्रस्य विशेषणं नास्ति खलु विचित्रा कृतिः इत्येव अस्ति अत्र यदि विचित्रं सूत्रस्य विशेषणं तर्हि विचित्रस्य सूत्रस्य इति भवेत् तथा नास्ति खलु अत्र इति कृत्वा विचित्रा इति कृतिः इत्यस्य विशेषणम् अतः तत्र लटि अपि तत्र क्रियाविशेषणरूपेण किमपि तत्र उच्यते विचित्रं करोति इति। अस्तु समीचीनम्। अस्तु तर्हि इदानीं तृजकाभ्यां कर्तरि इति तु अस्माभिः पूर्वमेव दृष्टम् इति कृत्वा तद् पुनः न क्रियते। तृजकाभ्यां कर्तरि इति सूत्रं पूर्वं दृष्टं तस्य अपवादः याजकादिभिश्च इत्यपि सूत्रं पूर्वं दृष्टमासीत् इति कृत्वा तद् न पश्यामः। इदानीम् अग्रिमसूत्रमस्ति कर्तरि च इति सूत्रं। तर्हि अत्र किं पुष्पा भगिनी पठितुमिच्छति वा? आं भगिनि। अस्तु पठतु। अस्तु कर्तरि च कर्तरि षष्ट्यन्तस्य सुबन्तस्य अकप्रत्ययान्तेन सुबन्तेन सह समासः न भवति। कर्तरि षष्ट्यन्तस्य सुबन्तस्य अकप्रत्ययान्तेन सुबन्तेन सह समासः न भवति। षष्ट्या कर्तरि अकेन न समासः। षष्ट्या कर्तरि अस्तु अकस्य विशेषणार्थम् अकस्य विशेषणार्थं कर्तृग्रहणं कृतम्। अकस्य विशेषणार्थं कर्तृग्रहणं कृतम्। अक इति स्वयं प्रत्ययः नास्ति परन्तु ण्वल् प्रत्ययस्य स्थाने अक इति आदेशः भवति। कर्तरि सप्तम्यन्तं च अव्ययं क्षम्यतां सुबामन्त्रिते पराङ्गवत् स्वरे इत्यस्मात् सूत्रात् सुप् इत्यस्य अनुवृत्तिः भवति। प्राक्कडारात् समासः इत्यस्मात् सूत्रात् समासः इत्यस्य अधिकारः। सः सुपा इत्यस्य अधिकारः। विभाषा इत्यस्य अधिकारः।
षष्ठी इत्यस्मात् सूत्रात् षष्ठी इत्यस्य अनुवृत्तिः न निर्धने इत्यस्मात् न निर्धारणे इत्यस्मात् सूत्रात् न इत्यस्य अनुवृत्तिः तृजकाभ्यां कर्तरि इत्यस्मात् सूत्रात् अक इत्यस्य अनुवृत्तिः भूत्वा तस्य विभक्तेः परिवर्तनं कृत्वा अकेन इति तृतीयान्तं तृतीयान्तं पदं भवति। तत्पुरुषः इत्यस्य अधिकारः अनुवृत्तिसहितसूत्रं कर्तरि षष्ठी सुप् अकेन सुपासः विभाषा न तत्पुरुषः समासः च। एकवारं वदामि अनुवृत्तिसहितसूत्रं कर्तरि षष्ठी सुप् अकेन सुपासः विभाषा न तत्पुरुषसमासः च। अस्तु अत्र कर्तरि च वदति षष्ट्यन्तं सुबन्तं तत् एकनिमिषम् षष्ट्यन्तं सुबन्तम् अकप्रत्यय तत्तु अकप्रत्यय ण्वुल् प्रत्ययस्य स्थाने आदेशः भवति। तद् प्रत्ययान्तेन तद् अक प्रत्ययान्तेन सुबन्तेन सह तत् सुप् आगच्छति तद् अन्तेन सह समासः न भवति इति। कर्तृग्रहणं कृतम् अकस्य विशेषणार्थं कर्तृग्रहणं कृतं तद् पूर्वे उक्तं न एतत् विशेषण कर्तृग्रहणं कृतं न उक्तं वा भगिनि? तद् भिन्नम् अस्ति भगिनि। ओके एतद् तदेव परन्तु तव सुभामन्त्रिते पराङ्गवत् स्वरे इति सूत्रस्य अर्थः कः इति एकवारं वदतु। सूत्रार्थः कः? कर्तरि षष्ठी सुप् कर्तरि षष्ठी सुप् तत्तु सुबन्तं षष्ठी अस्ति चेत् अकेन तत्तु अक प्रत्ययः अस्ति चेत् तत्तु अकेन सह सुपासः तत्तु अकेन सुपासः षष्ठी अस्ति चेत् तत्र विभाषा न तत्पुरुषः समासः अपि न भवति इति। तत्पुरुषसमासः न भवति अक सुबन्तेन अस्ति चेत् षष्ठी। अस्तु अत्र मया परिवर्तितमासीत् तद् इदानीं किमर्थं तद् न दृश्यते। अकस्य विशेषणार्थं कर्तृग्रहणं कृतम् इति तद् न भवेत् अत्र। किमर्थं तद् दृश्यते इति न जाने। अस्तु इदानीं न दृश्यते। अस्तु तर्हि अत्र पश्यति चेत् अत्र सूत्रार्थः इदानीं मम कृते स्पष्टं नास्ति। भवती किम् उक्तवती इति न अवगतं मया। किं वक्तुम् इच्छति अत्र? अनुवृत्तिसहितसूत्रं स्वीकृत्य एकवारं वदतु किम् अवगतम् इति। मया न बुद्धं भवती अवगतवती इति। षष्ठी सुबन्तमस्ति चेत् षष्ठी अकप्रत्ययः अस्ति चेत् तत् सुप् अत्र अकप्रत्यय उपयुक्त्वा षष्ठी अस्ति सुबन्तम् अस्ति चेत् अत्र तत्पुरुषसमासः न भवति इति। तयोः
कयोः न समासः न भवति? षष्ठी सुप् सुपे सुप् क्षम्यताम् अत्र षष्ठी सुप् सुबन्तम् अस्ति चेत् अकेन सह तत्तु तदपि सुप् अस्ति सुप् अस्ति तद् सह तत्पुरुषः समासः न भवति। कर्तरि इति पदस्य अन्वयः कुत्र? किं भगिनि? कर्तरि इति पदस्य अन्वयः कुत्र? कर्तरि इति क्षम्यतां तत्र कर्तरि कर्तरि षष्ट्यन्तस्य सुबन्तस्य किञ्चित् शृणोतु अत्र उषा भगिनी वदतु किम् अवगतम्? अस्तु कर्तरि षष्ठी सुप् अकेन सुपासः इति अस्ति। कर्तरि षष्ठी सुप् इति इत्यस्य कृते षष्ट्यन्तं पदं कर्तरि भवति। अनन्तरम् अकेन सुपासः अकप्रत्ययान्तेन यत् सुबन्तं भवति तत् सुबन्तप्रत्ययान्तेन। किमर्थं तप्रत्ययान्तेन? न अकेन अकप्रत्ययान्तेन। अकप्रत्ययान्तेन कुत्र भवति अकप्रत्ययान्तम्? अकप्रत्ययान्तेन अनन्तरसुबन्तं पदम् अस्ति चेत् द्वयोः पदयोः मध्ये समासः न भवति, षष्ठी तत्पुरुषसमासः न भवति इति। सो कर्तरि षष्ट्यन्तस्य सुबन्तस्य एकं पदम्, अनन्तरम् अकप्रत्ययान्तेन सुबन्तेन सह इति अन्यं पदं। द्वयोः पदयोः मध्ये षष्ठी तत्पुरुषसमासः न भवति इति। इत्युक्ते षष्ट्यन्तं पदं कर्तुः या षष्ठी विभक्तिः प्राप्ता। कर्तरि षष्ठी इति कर्तरि षष्ठी इति अनयोः कीदृशसम्बन्धः? कर्तरि षष्ठी कर्मणि षष्ठी इव भवति। या कर्तरि षष्ठी वयं चर्चितवन्तः। कर्तरि षष्ठी अपि विशेषणविशेष्यमेव, यद्यपि कर्तरि इति सप्तमी विभक्ति भवति, षष्ठी इति प्रथमा विभक्ति भवति। कर्तरि षष्ठी व्यधिकरणं भवेत् अपि समानविभक्तिकत्वं नास्ति अपि विशेषणविशेष्यं द्योतयति कर्तरि षष्ठी इति। कर्तरि षष्ठी सुप् कर्तरि षष्ठी सुप् अकेन सुपासः तत्पुरुषसमासः न इति। समीचीनं। कर्तरि षष्ठी सुप् कर्तरि षष्ठी सुप् इति कर्त्रार्थे षष्ठी विभक्त्यन्तं पदं प्राप्यते इति। कर्तरि षष्ठी सुप् अकेन सुपासः इति अक इति कृत्प्रत्ययान्तेन सुबन्तं भवति चेत् द्वयोः मध्ये समासः न भवति। अस्तु समीचीनम्। इदानीम् अकप्रत्ययान्तशब्दः अक इति कुत्र भवति? अक इति नुवुल् त्रिचौ इति अस्ति। अत्र नुवुल् इत्यस्य कृते युवोरनाकौ इत्यनेन उ इत्यस्य कृते उ स्थाने अक आयाति। उ न यु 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 ओ युवोरनाकौ स्थाने अक। तर्हि नूल् प्रत्ययः कस्मिन् अर्थे अस्ति? कर्त्रार्थे एव अस्ति। नुवुल् अपि त्रिच् द्वयोः अपि कर्त्रार्थे एव भवति। नूल् प्रत्ययः कर्त्रार्थे एव अस्ति चेत् कर्तुः का विभक्तिः भवति? कर्त्रार्थे अस्ति चेत् कर्तुः प्रथमा विभक्ति भवति। तर्हि अत्र कथं कर्तुः षष्ठी? कर्तृकर्मणोः कृति इत्यनेन कर्त्रार्थे भवति चेत् कर्त्रार्थे अस्ति चेत्
कर्तुः एव उक्तं भवति, कर्तुः एव उक्तं भवति चेत् कर्ता एव षष्ठी भवति। कथं भवति षष्ठी? कर्ता एव उक्तं भवति चेत् कथं षष्ठी? नो कर्ता एव उक्तं भवति चेत् कर्ता एव प्रथमा विभक्ति एव भवति। तर्हि कथं षष्ठी? हौ डिड् यु गेट् दट्? भावार्थे भवति चेत् एव अनुक्तकर्ता अनुक्तकर्म षष्ठी भवति इति कृत्वा नूल् प्रत्ययः अत्र कर्त्रार्थे न भवेत्। कर्त्रार्थे अस्ति चेत् अस्माकं षष्ठीविभक्तिः न लभ्यते। तर्हि नूल् प्रत्ययः अन्यस्मिन् अर्थे अपि भवति इति अत्र शिक्षा अस्ति। न केवलं कर्त्रार्थे भवति, अन्येषु अर्थेषु अपि नूल् प्रत्ययः भवति इति अत्र विषयः अस्ति। तर्हि इदानीम् अत्र उदाहरणं वयं पश्यामः। तत्र किं श्रीराममहोदय पठितुम् इच्छति वा? क्षम्यतां भगिनि। षष्ठी इत्येतत् किमर्थं तत्र एकं प्रथमाविभक्त्याम् अस्ति, तत्र षष्ठी इति, तत्र सप्तम कर्तरि इति सप्तम, तत् एकवारं मध्ये मध्ये भग्नः जायते। किं वक्तवती? एकक्षणं विवरणं करोति वा भगिनि? किं कर्तरि षष्ठी इत्यस्य विवरणं श्रूयते वा भगिनि? श्रूयते श्रूयते। तत् कर्तरि षष्ठी। अस्तु अस्तु। इत्युक्ते तत्र सूत्रकारः तत्र कर्तुः च इति न उक्तं खलु, कर्तुः च इति न उक्तं। सूत्रं तु कर्तरि च इति अस्ति, सप्तमी विभक्तौ अस्ति कर्तरि च इति। तर्हि अत्र कर्तरि इति पदमस्ति, अपि च षष्ठी सुप् अकेन सुपकः समस्यते इति अत्र विभाषा इति पदं न स्यात्। किमर्थं विभाषा इति स्थापितम्? अत्र विभाषा इति पदमपि न स्यात्। विभाषा इत्यस्य अधिकारः अस्ति, परन्तु अत्र विभाषा इति पदं नास्ति। इत्युक्ते विभाषा न समस्यते इति न अर्थः। अत्र कर्तरि च इति निषेधः अस्ति इति कृत्वा समासः न भवति इत्येव अर्थः। विभाषा इति पदम् अत्र त्यक्तव्यम् इति पदं तत्र न स्यात्। अस्तु, तर्हि कर्तरि षष्ठी इति तत्र सूत्रकारेण सप्तमी विभक्तौ एव तत्र उक्तमस्ति। तर्हि तस्य अन्वयः कथम् अन्वयः कथं करणीयः इति चेत् तत्र कर्तरि इति पदं षष्ठी इत्यनेन सह अन्वयः। तर्हि कथम् अन्वयः इति चेत् तत्र विशेषणमस्ति। इत्युक्ते सामान्यतया विशेषणविशेषयोः समानाधिकरण्यं भवति, समानविभक्तिकत्वं भवति। समानविभक्तिकत्वं विशेषणविशेषयोः समानविभक्तिकत्वं भवति, परन्तु अत्र समानविभक्तिकत्वं नास्ति चेदपि अत्र व्यधिकरणविशेषणम् इति वयं वक्तुं शक्नुमः। यतोहि कर्तरि इति तु षष्ठी इत्यस्य व्यावर्तनार्थम् अस्ति। षष्ठी यथा तत्र शुभदा भगिनी उक्तवती पूर्वं, षष्ठी इत्युक्ते कर्तरि षष्ठी भवितुमर्हति, कर्मणि षष्ठी भवितुमर्हति, कर्मविषयकं विषयिका षष्ठी, कर्तुविषयिका षष्ठी अथवा कर्तृविषयका षष्ठी, अपि च तत्र कृद्योगे षष्ठी इति एवं रीत्या सम्बन्धषष्ठी इति एवं रीत्या षष्ठीविभक्तिः भिन्नभिन्न अर्थेषु षष्ठीविभक्तिः भवति इति कृत्वा अत्र कर्तरि षष्ठी इति वदनेन अत्र स्पष्टतया षष्ठीविभक्तिं व्यावर्तयति। पाणिनिः षष्ठीविभक्तिं व्यावर्तयति इति कृत्वा कर्तरि इति अत्र सप्तमीरूपेण अत्र उक्तमस्ति। तर्हि कर्तृविषयिका षष्ठी, कर्तृविषयिका षष्ठी इति तथा किमपि वक्तव्यं तत्र विशेषणरूपेण। अस्तु भगिनि, स्पष्टं, धन्यवादः। अस्तु, तर्हि श्रीराममहोदय वक्तुमिच्छति वा? आं भगिनि, नमस्कारः। नमस्कारः। अत्र अग्रे उदाहरणमस्ति, यथा भवतः शायिका शीङ् स्वप्ने इति धातुतः नुल् प्रत्यान्तं योजित शायिका इति स्त्रीलिङ्गपदं निष्पन्नं। भवतः इति शब्दे कर्तरि षष्ठी विभक्तिः अस्ति। भवतः शायिका अनयोः पदयोः योगे यः षष्ठीसमासः प्राप्तः तस्य निषेधः भवति कर्तरि च इति सूत्रेण। अतः भवत्शायिका इति समासः न भवति। अत्र भगिनी तत्र नुल् अथवा नुच् इति वा सन्देहः अस्ति। नुच् इति स्त्रीलिङ्गे भवति वा इति? क्षम्यताम्, अत्र द्वयमपि भवितुमर्हति। नूल् अपि भवितुमर्हति, नुच् अपि भवितुमर्हति। नूल् इत्यत्र तु अग्रे उक्तमस्ति, अत्र एकं वार्तिकम् अस्ति। वार्तिकेन नूल् प्रत्ययः भावार्थे भवति,
अथवा तत्र किं परिगणितेषु अर्थेषु नुच् प्रत्ययः अपि भवति इति कृत्वा अत्र यत्किमपि वयं स्वीकर्तुं शक्नुमः। अस्तु अस्तु तर्हि नुल्वय स्वीकृत्य परिचितः अस्ति। भवतः चायिका इत्यत्र चायिका इति नुल् प्रत्ययान्तं यथा अस्माभिः चर्चितं युवरणको इति सूत्रेण तत्र अक् इति आदेशः भवति इति कृत्वा अपि च तत्र स्त्रीलिङ्गे अक् इत्यस्य इकारादेशः किमपि भवति शायिका इति पदं निष्पन्नं भवति स्त्रीलिङ्गे एवमस्ति। तर्हि शायिका इति तु अस्तु अत्र अत्र प्रायः एवमस्ति वाक्यं लटि इति वक्तव्यमस्ति चेत् तर्हि तत्र भवान् शेते प्रायः शयितुम् अर्हति इति तस्मिन् अर्थे तत्र भावं बोद्धुं तत्र शायिका इति पदं प्रयुक्तमस्ति। तर्हि तत्र भवान् इति कर्तृपदमस्ति। कर्ता यदि शायिका इति कृत् प्रत्ययेन यदि वयं रचयामः वाक्यं रचयामः तर्हि शायिका इति नुल् कृत् इति उपयुज्य वयं रचयामश्चेत् शायिका इति भवति। शेते इत्यस्मिन् स्थाने शायिका। तर्हि अत्र भावार्थे अस्ति इति कृत्वा तत्र कर्तुः षष्ठी भवति कर्तृकर्मणो कृति इति भवतः शायिका इति निष्पन्नम्। इदानीं तु अत्र कर्तरि च अत्र कर्तर्ते अस्ति षष्ट्यन्तम्। इदानीं शायिका इति शब्दः अपि अकेन सुप इत्युक्ते अकान्तः अस्ति अकेन सुप सः न तत्पुरुषसमासः इति। तर्हि भवतः इति षष्ट्यन्तं सुप् शायिका इति अकेन सुपासः न समस्यते इति अर्थः। तर्हि भवतः चायिका इत्यस्य भवच्छायिका इति रूपं न भवति अनेन सूत्रेण निषिध्यते इत्यर्थः। समीचीनम्। अत्र वस्तुतः काशिकाकारस्य अपि च सिद्धान्तकौमुदीकारस्य मतभेदः वर्तते। अत्र कर्मणि च अपि च कर्तरि च इत्यनयोः विषये अपि च तृजकाभ्यां कर्तरि इति त्रयाणां विषये तत्र मतभेदः अस्ति कथं तत्र सूत्रस्य अर्थः। परन्तु अन्ततः गत्वा इत्युक्ते तत्र यदत्र उक्तं विषयः तु समानः अस्ति परन्तु केन सूत्रेण किं भवति इत्यत्र एव भेदः अस्ति। अत्र भवतः शायिका इत्यस्य तत्र काशिकाकारः तु कर्मणि च इति सूत्रेण भवति इति सः वदति न तु कर्तरि च इति सूत्रेण इति तत्र मतभेदः अस्ति। परन्तु अत्र तु सिद्धान्तकौमुदीकारस्य मतानुरोधेन प्रदर्शितम् अस्ति इति स्मर्तव्यं। परन्तु अन्ततो गत्वा भवच्छायिका इति समासः तु न भवति इति तु समीचीनं। परन्तु केन सूत्रेण इत्यत्र मतभेदः अस्ति। अस्तु अग्रे अपि पठतु महोदय। भगिनी एक प्रश्नः अस्ति तत्र विभाषा आगच्छति न तदेव मया विभाषा कथम् आयाति इति विभाषः नास्ति भगिनी अत्र नास्ति अस्तु अस्तु महोदय अग्रे पठतु। अपि च शायिका इत्यस्य अर्थः कः? शायिका इत्युक्ते शयनक्रिया इति अर्थः। शेते इति एव अर्थः। अस्तु योजकाभ्यां कर्तरि इत्यस्मात् सूत्रात् केवलम् अक इत्यस्य अनुवृत्तिः भवति कर्तरि च इति सूत्रे। अत्र तृच् इत्यस्य अनुवर्तनं न भवति यतोहि तृच् प्रत्ययः कर्तरि कृत् इति सूत्रस्य आधारेण कर्तर्थ एव विधीयते।
फलितार्थः एवं यत् यदि प्रत्ययः कर्तार्थे अस्ति तर्हि कर्ता उक्तः भवति तेनैव प्रत्ययेन। कर्ता उक्तः इति कारणेन कर्तुः प्रथमा एव भवति, अतः कर्तार्थे षष्ठी न भवत्येव। यदा कर्तार्थे षष्ठी एव न सम्भवति तर्हि तया सह समासस्य प्रसङ्गः अपि न सम्भवति। यदि प्राप्तिः एव नास्ति तर्हि तस्य निषेधः कथं वा स्यात्। अतः कर्तरी च इति सूत्रे त्रिजगाभ्यां कर्तरी इत्यस्मात् सूत्रात् केवलम् अक इत्यस्य अनुवृत्तिः भवति, न तु तृच् इत्यस्य। अस्तु, अत्र त्रिजगाभ्यां कर्तरी इति सूत्रं इत्युक्ते द्वितीयपादे 15तमं सूत्रम् अस्ति। 15 सूत्रमस्ति, तमं न भवति, 15 सूत्रम् अस्तु। 15 सम्यक् नास्ति, तत्र किं भवति? 15 खलु? 15 सूत्रं दशन् इति न दशन् इति प्रातिपदिकं न। पञ्च आरभ्य तत्र लिङ्गभेदः न भवति खलु? 15 सत्यं, लिङ्गभेदः नास्ति। 20 समासः कृत्वा वदतु 15 सूत्रम् इति। समासः न भवति, संख्यायोः समासः न भवति, सम न भवति, समस न भवति। अस्तु, 15 सूत्रम् 15 सूत्रमिति एव वक्तव्यम्। यतोहि 15 सूत्रम् इति वदामः, प्रायः तत्र पूर्णप्रत्यान्तं स्वीकृत्य 15th सूत्रं खलु, 15 सूत्रम् इति वक्तव्यं वा? 15th सूत्रम् इति अत्र 15 इति भवति वा? पञ्चमं, षष्ठ, सप्तमम्, अष्टमं, नवमं, दशमम् इति वक्तव्यं। अस्तु, 16तमम् अत्र अग्रे कर्तरी च इति 16मं सूत्रमस्ति। तर्हि अग्रिमसूत्रमेव अस्ति। तर्हि अनुवृत्ति विषये अत्र चर्चा वर्तते। अत्र त्रिजगाभ्यां कर्तरी इत्यत्र त्रिज् अपि उक्तः अस्ति, अक इत्यपि उक्तः अस्ति। तु कर्तरी च इत्यत्र कर्तर्थे या षष्ठी तया सह केन सह न समस्यते इति प्रश्नः उदेति। तत्र तृच् प्रत्यान्तेन सह न समस्यते वा, अथवा अकाभ्याम् अकेन सह न समस्यते वा, अथवा उभाभ्यां न समस्यते वा इति। अत्र तु कर्तरी च इति उक्तसामर्थ्यात्, कर्तरी इति उक्तसामर्थ्यात् षष्ठी कर्तर्थे अस्ति। अपि च तृच् प्रत्ययः सः प्रत्ययः कर्त्रार्थे विहितः भवति। यदि प्रत्ययः कर्त्रार्थे विहितः भवति तर्हि कर्ता उक्तः अस्ति। तर्हि यदि कर्तृपदं वाक्ये अस्ति तत्पदं प्रथमायाम् एव भवति उक्तसामर्थ्यात्। इदानीम् इति कृत्वा तत्र षष्ठी एव न भवति इति, कर्तुः षष्ठी एव न भवति इति आशयः। यदि तृच् प्रत्ययः प्रयुक्तः अस्ति वाक्ये, कर्त्रार्थे अस्ति तृच् प्रत्ययः इति कृत्वा कर्तृपदं प्रथमायामेव भवति इति कृत्वा षष्ठी न भवति। षष्ठी न भवति चेत् समासः एव, अत्र प्रसङ्गः एव नास्ति, समासस्य प्रसङ्गः एव नास्ति। तर्हि कर्तरी च इति सूत्रेण निषेधः अपि न भवति। इति कृत्वा अत्र अनुवृत्तिः कस्य इति चेत् तत्र अक इति भागः अस्ति, तस्य एव अनुवृत्तिरूपेण स्वीक्रियते। इति कृत्वा कर्तरी च इति सूत्रे कर्तरी षष्ठी सुप् अकेन सुपासः इति तत्र अनुवृत्तिसहितसूत्रम् अस्ति इति आशयः। समीचीनम्। अत्र किम् अस्ति इति चेत् त्रिजकाभ्याम् इति पदं तत्र कीदृशपदं? त्रिजकाभ्याम् इति तृतीयायाम् अस्ति,
अत्र सः सुप त्रिजगाभ्यां सः सुप इति ऋजकाभ्याम् इति पदं व्यस्तप्रयोगः वा समस्तप्रयोगः वा? अत्र समस्तप्रयोगः अस्ति। तृच् च अकश्च इति इतरेतरः द्वन्द्वः इति कृत्वा केवलं कथं समस्तपदे केवलम् एकस्य भागस्य अनुवृत्तिः कथं भवितुम् अर्हति इति प्रश्नः जायते। सत्यम्। इत्युक्ते सामान्यतया तथा न भवति। यत्र समस्तपदमस्ति सम्पूर्णतया एव अनुवृत्तिः भवति। अत्र सिद्धान्तकौमुदीकारः समस्तपदात् केवलम् अक इति भागं स्वीकृत्य अनुवृत्तिरूपेण स्वीकृतम्। परन्तु काशिकाकारः तथा न वदति, तद् न अङ्गीकरोति। सः तृजकाभ्यां कर्तरि इत्यत्र सम्पूर्णतया तृज अनयोः द्वयोः अनुवृत्तिः इति स्वीकृत्य तदनन्तरं सः भिन्नरीत्या प्रतिपादयति इति तत्र मतभेदः अस्ति। कथं प्रतिपादनीयम् इत्यत्र मतभेदः अस्ति। परन्तु कौमुदीकारः अत्र वदति, अत्र प्रतिपादयति यत् अत्र तृजकाभ्याम् इति अनुवृत्तिः अस्ति चेदपि, यदि सम्पूर्णतया अनुवृत्तिः अस्ति चेदपि तत्र तृच् इत्यस्य अत्र व्यवहारः न भवति, यतोहि तत्र समासः एव न लभ्यते, षष्ट्यन्तपदमेव न लभ्यते इति कृत्वा तथापि वयं वक्तुं शक्नुमः तृजकाभ्याम् इति द्वयोः अनुवृत्तिः अस्ति, परन्तु तृच् इत्यस्य अन्वयः अत्र न भवति इति वक्तव्यम् अस्मिन् सूत्रे। सत्यं। समीचीनं। समीचीनं, धन्यवादः। धन्यवादः। तर्हि इदानीम् अग्रे नूल् त्रिचौ इति तत्र किम् उमा भगिनी पठितुम् इच्छति वा? अस्तु, तर्हि विजयलक्ष्मी भगिनी पठतु। आं भगिनि। नूल् त्रिचौ इति सूत्रेण सर्वेभ्यः धातुभ्यः नूल् त्रिच् च विहितौ भवतः। कर्तरि कृत् इत्यनेन कर्तृर्थे एतौ प्रत्ययौ भवतः। नूल् प्रत्ययस्य स्थाने अक इति आदेशः भवति युवोरनाकौ इति सूत्रेण। नूल् इति प्रत्ययः अपि सामान्यतया कर्तृर्थे एव भवति, तर्हि कर्तुः कथं षष्ठी प्राप्यते? अग्रे अपि पठामि वा भगिनि? आमां, पठतु। किन्तु धात्वर्थनिर्देशे नूल् इति वार्तिकेन नूल् प्रत्ययः धात्वर्थे भवति। धात्वर्थः नाम भावार्थः इति। अयं नूल् प्रत्ययान्तः शब्दः स्त्रीलिङ्गे भवति, अतः नूल् प्रत्ययान्तस्य योगे अनुक्तकर्तुः षष्ठी भवति कर्तृकर्मणोः कृति इति सूत्रेण। एतादृशस्य षष्ट्यन्तस्य समर्थेन सुबन्तेन षष्ठीसमासः प्राप्तः अस्ति षष्ठी इति सूत्रेण। तस्य निषेधः क्रियते कर्तरि च इति सूत्रेण। नूल् त्रिचौ इति सूत्रेण सर्वेभ्यः धातुभ्यः नूल् अपि च त्रिच् प्रत्ययौ विहितौ भवतः। अत्र कर्तरि कृत् इति सूत्रेण नूल् प्रत्ययः कर्तृर्थे एव भवति। प्रत्ययस्य नूल् प्रत्ययस्य स्थाने युवोर् अनाकौ इति सूत्रेण वकारस्य स्थाने अक इति आदेशः भवति। एवं नूल् प्रत्ययः कर्तृर्थे सामान्यतया भवति। तर्हि अत्र कर्तुः षष्ठी कथं भवितुम् अर्हति इति प्रश्नः उदेति। तत्र धात्वर्थनिर्देशे नूल् इति वार्तिकेन नूल् प्रत्ययः न केवलं कर्तृर्थे भवति, अपि च धात्वर्थे अपि भवितुम् अर्हति इति सिद्धान्तः। धात्वर्थः नाम भावार्थे भवति, अतः नूल् प्रत्ययान्त शब्दः
अतः न नुल् प्रत्ययान्तः शब्दः स्त्रीलिङ्गे सर्वदा स्त्रीलिङ्गे भवति वा भगिनी धात्वर्थे यदि भवति? आमाम्, अत्र तु धात्वर्थे सर्वदा स्त्रीलिङ्गे भवति। शायिका आसिका एवं। अस्तु अस्तु। सो धात्वर्थे भावार्थे दट् इस् यदा नुल् प्रत्ययः विहितः भवति तदा नुल् प्रत्ययान्तः स्त्रीलिङ्गे एव भवति। अतः नुल् प्रत्ययस्य योगे अनुक्तकर्तुः षष्ठी भवति कर्तृकर्मणोः कृति इति सूत्रेण। एतादृशस्य षष्ट्यन्तस्य समर्थेन सुबन्तेन षष्ठीसमासः प्राप्तः षष्ठी इति सूत्रेण, परन्तु तस्य कर्तरि च इति सूत्रेण निषेधः क्रियते। तदेव अत्र कर्तरि च इति सूत्रस्य किं कार्यं। समीचीनम्। इत्युक्ते कर्त्रार्थे नूल् प्रत्ययः इति न अर्थः, परन्तु कर्तरि या षष्ठी प्राप्ता अस्ति नूल् प्रत्ययान्तस्य योगे, कर्तरि या षष्ठी प्राप्ता अस्ति नूल् प्रत्ययान्तस्य योगे कर्तरि षष्ठी कदा भवति इति चेत् सामान्यतया नूल् प्रत्ययः कर्त्रार्थे एव भवति इति कृत्वा कर्ता उक्तः भवति, यतः कर्तुः प्रथमाविभक्तिः एव सामान्यतया दृश्यते। तर्हि अत्र कथं षष्ठीविभक्तिः इति चेत् अत्र नूल् प्रत्ययः न केवलं कर्त्रार्थे भावार्थे अपि नूल् प्रत्ययः भवति। अनेन वार्तिकेन धात्वर्थनिर्देशे नूल् इत्यनेन भावार्थे अपि भवति। यदा भावार्थे भवति तदानीं स्त्रीलिङ्गे भवति। नूल् प्रत्ययान्तशब्दः भावार्थे चेत् तदानीं कर्ता अनुक्तः इति कृत्वा कृद्योगे षष्ठीविभक्तिः जायते कर्तुः। इदानीं कर्तुः षष्ठीविभक्तिः अस्ति, नूल् प्रत्ययान्तशब्दः अपि अस्ति स्त्रीलिङ्गे, तर्हि अनयोः समासः भवति वा षष्ठी इति सूत्रेण इति चेत् तत्र तस्य निषेधः क्रियते कर्तरि च इति सूत्रेण। इति कृत्वा समासः न भवति। यथा तत्र भवतः शायिका इत्यत्र समासः न भवति। यत्र शायिका इति नूल् प्रत्ययान्तशब्दः इति वक्तुं शक्यते। धात्वर्थनिर्देशे नूल् इत्यनेन शायिका इति पदं प्राप्तं। तस्य योगे कर्ता अनुक्तः इति कृत्वा कर्तुः षष्ठीविभक्तिः, अतः तत्र षष्ट्यन्तपदस्य शायिका इति पदेन सह समासः न भवति कर्तरि च इति सूत्रेण इति वक्तुं शक्यते। अत्र भिन्नरीत्या अपि चिन्तनं शक्यते। शायिका इत्युक्ते तत्र काचित् महिला शयनं करोति इति न अर्थः। शायिका इत्युक्ते योर् टर्न् टु स्लीप् इति वा? आमां, शायिका न, अत्र क्रमार्थे अस्ति चेत् अत्र अग्रे उच्यते। नूच् प्रत्ययः अस्ति चेत् क्रमस्य विषये अस्ति तत्र। योर् टर्न् टु स्लीप् इति क्रमस्य। नूल् प्रत्ययस्य अर्थे तत्र योर् टर्न् टु स्लीप् इति न अर्थः। नूल् प्रत्ययस्य अर्थः शयनम् इति एव अर्थः। शयनस्थानम् इति न, द आक्ट् आफ् स्लीपिङ्ग् इति एव। आक्ट् आफ् स्लीपिङ्ग् इति एव अर्थः। धात्वर्थनिर्देशे नूल् इत्यनेन विशेषार्थः तत्र अर्थः न उक्तः। तत्र अग्रे यत् सूत्रमस्ति पर्याय आरोहणोत्पत्तिषु नूच् इति, तत्र योर् टर्न् सर्वं तत्र आयाति। परिपाटिक्रमः इति तत्र आयाति। तत्र तु भवतः क्रमः अस्ति, शयनस्य क्रमः अस्ति इति तथा वक्तुं शक्नुमः। इत्युक्ते तत्र ये अर्थाः उक्ताः अस्ति तेषु अर्थेषु नूच् प्रत्ययः भवितुमर्हति, स्त्रीलिङ्गे भवति। अस्तु, तस्य विषये वयम् अग्रिमसप्ताहे पठिष्यामः। इदानीं समयः अतीतः इति कृत्वा अत्र स्थगनं कुर्मः। इतोपि तत्र एकः एव भागः अस्ति। भगिनी, ईक्ष्टिपौ धातुनिर्देशे अपि अस्ति। अत्र एतदपि धातुनिर्देशे इति अस्ति खलु? धातुनिर्देशे इति नास्ति भगिनी, अत्र धात्वर्थनिर्देशे नूल् अर्थनिर्देशे इति भेदः अस्ति। धात्वर्थः इत्युक्ते भावार्थे नूल् प्रत्ययः इत्यर्थः। अस्तु, तर्हि अत्र स्थगनं कुर्मः। धन्यवादः, नमस्कारः। धन्यवादः भगिनी। भगिनी, समासगणे स्थापयति वा भगिनी रेकार्डिङ्ग्? रेकार्डिङ्ग् अहं वेब्सैट् मध्ये एव स्थापयामि। भिन्न जालपुटे स्थापयित्वा अस्माकं वेब्सैट् मध्ये स्थापयामि।
अस्तु अस्तु website is open because there was problem. Yeah, is open. Archives is still down. Archive is still down. Amam.